श्रीमद्भागवतमहापुराणं सप्तमस्कन्धः अथ अष्टमोऽध्यायः। ஏழாவது ஸ்கந்தம் எட்டாவது அத்தியாயம் நரசிம்மஸ்துதிः ஸ்லோகம் 40 56 வரை. பிரம்மோவாச்ச நதோஸ்ம்யனந்தாய துரந்தசக்தயே विचित्रवीर्याय पवित्रकर्मणे विश्वस्य सर्गस्थितिसंयमान् गुणैः स्वलीलया सन्धदते व्ययात्मने। श्रीरुद्र उवाच कोपकालो युगान्तस्ते हतोऽयमसुरोल्बकः तत्सुतं पाह्युपसृतं भक्तं ते भक्तवत्सलः। इन्द्र उवाच प्रत्यानीताः परमभवता त्रायतानस्वभागा दैत्याक्रान्तं हृदयकमलं त्वद्गृहं प्रत्यबोधे कालग्रस्तं कियदितमहो नाथ शुश्रूषतां ते मुक्तिस्तेषां न हि बहुमता नारसिंहापरैः किम्। ऋषयः ऊचुः त्वं नस्तपः परममात्थ यदात्मतेजो येनेदमादिपुरुषात्मगतं ससर्ज तद्विप्रलुप्तममुनाद्य शरण्यपाल रक्षागृहीत वपुषा पुनरन्वमंस्थाः। पितरः ऊचुः श्रद्धानिनोधिबुभुजे प्रसभं तनूजैः दत्तानि तीर्थसमयेऽप्यपिबत्तिलाम्बो तस्योद्धरान्नखवितीर्णवभाद्य आर्चत् तस्मै नमो नृहरयोऽखिलधर्मगोप्त्रे। सिद्धा ऊचुः यो नो गतिं योगसिद्धामसाधुरहारशीद्योगतपोबलेन नानादर्पं तं नकैर्निर्ददार तस्मै तुभ्यं प्रणतास्मो नृसिंह। विद्याधरा ऊचुः विद्यां पृथग्धारणयानुराद्धां न्यषेददज्ञो बलवीर्यतृप्तः स येन संख्ये पशुवद्धतस्तं माया नृसिंहं प्रणतास्म नित्यम्। नागा ऊचुः येन पापेन रत्नानि स्त्रीरत्नानि हृदानि नः तत्वक्षः पाटनेनासां दत्तानन्दनमोऽस्तु ते। मनवः ऊचुः मनवो वयं तव निदेशकारिणो दिदीजेन देव परिभूतसेतवः भवता कलस्सौपसंहृतप्रभो करवामते किमनुषाधिकिङ्करान्। प्रजापतयः ऊचुः प्रजेशा वयं ते परेशाभिसृष्टा नयेन प्रजा वै सृजामो निषिद्धाः स एष त्वया भिन्नवक्षानुशेते जगन्मङ्गलं सत्त्वमूर्तेऽवतारः। गन्धर्वा ऊचुः वयं विभो ते नटनाट्यगायका येनात्मसाद्वीर्यबलौजसा कृताः स एष नीतो भवता दशामि मां किमुत्पतस्तः कुशलाय कल्पते। चारणा ऊचुः हरे तवाङ्घ्रिपङ्कजं भवापवर्गमाश्रिताः यदेष साधुहृच्चयस्त्वया सुरसमापितः। यक्षा ऊचुः वयमनुचरमोह्याः कर्मभिस्ते मनोज्ञैस्तैः द्वितिसुतेन प्रापिता वाहकत्वं
स तु जनपरितापं तत्कृतं जानता ते नरहर उपनीतः पञ्चतां पञ्चविंश किं पुरुषा ऊचुः वयं किं पुरुषास्त्वं तु महापुरुष ईश्वरः अयं कुपुरुषो नष्टो धिक्कृतः साधुभिर्यदा वैतालिका ऊचुः सभासु सत्रेषु तवामलं यशो हीत्वा सपर्यां महतीं लभामहे यस्तां व्यनैषीद्भृशमेष दुर्जनो दृष्ट्या हतस्ते भगवन्यथामयः किन्नरा ऊचुः वयमीश किन्नरगणास्तवानुगा दिदिजेन विष्टिममुनानुकारिताः भवता हरे सवृजिनो वसादितो नरसिंहनाथ विभवाय नो भव विष्णुपार्षदा ऊचुः अद्यैदद्धरि नररूपम् अद्भुतं ते दृष्टं न शरणत सर्वलोकशर्म सोऽयं ते विधिकर ईश विप्रशप्तस्तस्येदं निधनमनुग्रहाय विद्मः इति श्रीमद्भागवते महापुराणे प्रह्लादानुचरितदैत्यराजवधे नरसिंहस्थवो नाम अष्टमोऽध्यायः। इति नरसिंहस्तुतिः समाप्तः। हरे नमः हरे नमः हरे नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द।